आजातः इति सोऽङ्गाः जातो विश्वा जातो विश्वा विश्वा पद्मानि पद्मानि विश्वा पद्मानि अन्यप्रा सद्मानि सद्मान्यप्राः इत्यप्रा जातो जातः सवजातः जातो गर्भो जातो गर्भः अस्ते गर्भो अस्ते शिरोदस्य अग्रे चारो विभृत ओषचीष् विभृत ओषचीषु ओषचीष्पित्योषचीषु शिशुः शिशुः परि तमां सिक्तो नक्तों स्तमां चितमां सिक्तो मातृभ्यः प्रप्रमातृभ्यः मातृभ्यो अधे मातृभ्य इति मातृभ्यः सा विष्णुर्विष्णुरिच्छा परमं परममिच्छयच्छा परमम् अस्य विद्वान् विद्वानस्यास्य विद्वान् जातो विद्वान् जातः जातो बृहन् जातो बृहन् बृहन्नभि अभिपात्यभ्या अभिपाते तृतीयं पाति तृतीयम् तृतीयम् आसायद्यदासासायत् अस्य पयः पयो अस्यास्य पयः अक्रतपजो अक्रता अकृतस्वं स्वमकृताकृतस्वं सजेतसोऽभ्या अभिसजेतसोऽभ्या सजेतसो अभ्या अभिसजेतसो अभि अभ्यर्चन्त्यभ्या अभ्यर्जन्ते अत्रेत्यत्र पितृभृतो जनित्रीर्जनित्रीः पितृभृतो जनित्री जनित्रीरन्नावृतमन्नवृतं जनित्रीरन्नावृतम् अन्नवृतमित्यन्नवृतम् पुनरन्यरूपा अन्यरूपाः पुनः पुनरन्यरूपा अस्यन्यरूपा अन्यरूपा असे अन्यरूपा इत्यन्यरूपा त्वं विक्षु विक्षुत्वं त्वं विक्षु विक्षु मानुषेषु मानुषीषु होता होता मानुषीषु होता होता आरञ्जित्ररचं होता आरञ्जित्ररचं ध्वरस्य चित्ररचमिति चित्ररचम् यज्ञस्य केतुं यज्ञस्य केतुं केतुं वृषन्तं प्रत्यर्जिन् देवस्य देवस्य मह्ना देवस्य मह्ना श्रिया मह्ना श्रिया त्वा अग्निमग्निं दत्त्वा अग्निम् सतु वस्त्राण्यथा वसानो
पेशनानः पेशनानि पेशनानि वसानः वसानो अग्निरग्निर्वसानो वसानो अग्निः अग्निर्नाभानाभाग्निरग्निर्नाभा पृथिव्याः पृथिव्यानाभानाभा पृथिव्याः पृथिव्या इति पृथिव्या जातो जातो अरुषो अरुषो जातः जातः पदे पदे जातो जातः पदे पद इडा आजाः पदे पद इडा आजा इला आयाः पुरोहितः पुरोहित इला आयाः पुरोहितः पुरोहितो राजन् राजन् पुरोहितः पुरोहितो राजन् पुरोहित इति पुरोहितः यक्षि यक्षि राजन् राजन् यक्षि यक्षीहेह यक्षि यक्षीह देवान् देवानि हेह देवान् देवानिति देवान् याहि द्यावा पृथिवी द्यावा पृथिवीः द्यावा पृथिवी द्यावा पृथिवी अग्ने द्यावा पृथिवी द्यावा पृथिवी अग्ने द्यावा पृथिवी इति द्यावा पृथिवी उभे उभे अग्नेऽग्न उभे सदा सदोभे उभे सदा उभे इत्युभे पुत्रः पुत्रः सदा सदा पुत्रः पुत्रो पुत्रः पुत्रो न मातरा मातरा नन मातरा मातरा तदंस तदंस मातरा मातरा तदंस चेति ततञ्च याहि याहि प्रप्रजाहि याह्यच्चाच्च याहि याह्यच्च छो शत उशतोच्छो शतः शतो जविष्ठ यविष्ठो शत उशतो जविष्ठ जविष्ठाथ जविष्ठाथ वह वह चा वह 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 सहस्य सहस्य वह वह सहस्य सहस्येह सहस्येह देवान् देवानि हेह देवान् देवानिति देवान् प्रीहि देवान् देवान् विप्रीहि विप्रीहि देवान् देवान् उशतो देवान् देवान् उशतः उशतो जविष्ठ यविष्ठो शत उशतो जविष्ठ विद्वान् विद्वान् जविष्ठ जविष्ठ विद्वान् विद्वान् कृतून् विद्वान् विद्वान् कृतून् ऋतुपते ऋतुपते यज यज ऋतुपत ऋतुपते यज यजेह यज यजेह ये दैव्या दैव्या ये दैव्या ऋत्विजस्ते पिस्तेभिरृत्विज ऋत्विजस्तेभिः अग्ने त्वन्दमग्ने ज्ञे त्वम् अर्णामस्य अर्णामोद्र अर्णामसि आयजिष्ठ इत्यायजिष्ठः मन्धातास्यसि मन्धाता मन्धातासि द्रविणोदा द्रविणोदा अस्य द्रविणोदा द्रविणोदा ऋताव ऋतव द्रतवा द्रविणोदा द्रविणोदा ऋतावा द्रविणोदा इति द्रविणः गाः ऋतवेत्रितवा स्वाहा भजं भजं स्वाहा स्वाहा भजं स्वयं स्वयं वयं भजं कृणवाम कृणवाम हवींषि हवींषि कृणवाम कृणवाम हवींषि देवो हवेंषि हवेंषि देवः देवो देवान् देवान् देवो देवो देवान् यजत यजत देवान् देवान् यजत यजत्वग्निर्यजत यजत्वग्निः अग्निरग्निरग्निरर्हन् अर्हन्नित्यर्हन् देवानां देवानामा देवानां देवानामप्यपि देवानां देवानामपि पन्थामगन्मागन्मपन्थां पन्थामगन्मा प्रवोढमिति प्रवोढम् विद्वान् सव विद्वान् विद्वान् सः होता होता सः ऋतून् कल्पयाति कल्पयात् ऋतून् कल्पयाति कल्पयातीति कल्पयाति विद्यद्वाः वयं वयं वो वयं वयं प्रमिनाम प्रमिनाम वयं वयं प्रमिनाम प्रमिनामौ व्रतानि व्रतानि प्रमिनाम प्रमिनामौ व्रतानि प्रमिनामेते प्रमिनाम विदुषां विदुषां व्रतानि
विदुषामि विदुषाम् विदुषाम् देवा देवा विदुषाम् विदुषाम् देवा देवा अविदुष्टरासो विदुस्तरासो देवा देवा अविदुष्टरासः अविदुस्तरास इत्यविदुः परासः अग्निष्टत्तदग्निरग्निष्टत् विश्वम् विश्वम् तत्तद्विश्वम् विश्वमापृणाति पृणात्या विश्वम् विश्वमापृणाति आवृणाति विद्वान् पृणाति पृणाति विद्वान् विद्वान् विद्वान्येभिः देवान् देवान्येभिर्येभिर्देवान् देवान् ऋतुभिर्देवान् देवान् ऋतुभिः कल्पयाति कल्पयात् ऋतुभिर्ऋतुभिः कल्पयाति ऋतुभिरित्यतुभिः कल्पयातीति कल्पयाति कत्रापाकत्रा यद्यत्वा कत्रा मनसा मनसा पाकत्रापा कत्रा मनसा मनसादेन दक्षादेन दक्षा मनसा पाकत्रेते पाकत्रा देन दक्षादेन दक्षा मनसा मनसादेन दक्षा देन दक्षादेन दक्षादेन दक्षादा देन दक्षा विदेन दक्षा यज्ञस्य यज्ञस्य नम यज्ञस्य यज्ञस्य मन्मते मन्मते यज्ञस्य यज्ञस्य मन्मते मन्मते मत्यासो मत्यासो मन्मते मन्मते मत्यासः सहिति मत्यासः अग्निष्टत्तदग्निरग्निष्टत् होता होता तत्तद्धोता होता कृतवित्कृतविद्धोता होता कृतवित् विजानन् विजानन् कृतवित्कृतविद्विजानन् कृतविदिते कृतवित् विजानन्यजिष्ठो निजिष्ठो विजानन् विजानन्यजिष्ठः जानन्यते विजानन् निजिष्ठो देवान् देवान्यजिष्ठो निजिष्ठो देवान् देवान् ऋतुषो देवान् देवान् ऋतुषः ऋतुषो यजाति यजात् ऋतुषो यजाति ऋतुष इत्यतुषः जातीति यजाति विश्वेषां हि विश्वेषां विश्वेषां हि अध्वराणाम् हित्यध्वराणामध्वराणामध्वराणामनेकम् चित्रम् चित्रमनेकमनेकम् चित्रम् चित्रम् केतुम् केतुम् चित्रम् चित्रम् केतुम् जनिता केतुम् केतुम् जनिता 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 जजान जजानत्वा जजाना जजानेते जजाना स आयजस्व यजस्व स आयजस्व आयजस्व नृपतिर्नृपतिर्यजस्व यजस्व नृपति नृपतेरन्वनो नृपतेरनो नृपति क्षाः क्षा अन्वनुक्षाः स्पार्हा स्पार्हाः क्षाः क्षा स्पार्हा स्पार्हा इषस्पार्हा स्पार्हा इषाः शिशाः क्षुमतीः क्षुमतीरिष इषाः क्षुमतीः क्षुमतेर्विश्वजं या विश्वजं याः क्षुमतेर्विश्वजं याः क्षुमतीरिति क्षुमतीः विश्वजं या इति विश्वजं याः त्वायञ्जन्त्वा द्यावा पृथिवे द्यावा पृथिवे द्यावा पृथिवे पृथिवी द्यावा पृथिवी द्यावा पृथिवी द्यावा पृथिवे इति द्यावा पृथिवे त्वायञ्जन्त्वा त्वापाः स्पष्टा स्पष्टा आपस्पष्टा त्वष्टा त्वष्टायम् त्वायञ्जन्त्वा सुजनिमा सुजनिमा त्वा सुजनिमा सुजनिमा जजान जजान सुजनिमा सुजनिमा जजान सुजनिमेते सुजनिमा जजानेति जजाना पन्थामन्मनपन्थां पन्थामनो प्रविद्वान् प्रविद्वानन्मनः प्रविद्वान् विद्वान् पितृजानं पितृजानं प्रविद्वान् प्रविद्वान् पितृजानं प्रविद्वानिति प्रविद्वान् पितृजानं जुमत् जुमत् पितृजानं पितृजानं जुमत् ज्ञानमिति पितृज्ञानं जुमदग्ने जुमत् जुमदग्ने ज्ञानमिति ज्ञानमत् ज्ञेतमिधानो अग्नेज्ञेतमिधानः समिधानोऽपि विसमिधानः समिधानोऽपि समिधानलिते समिधानः पाहि पाहि विविभाहि भाहेति भाहे इनोराजन् राजन्निन इनोराजन् राजन् रतिः रतिः समिद्धः समिद्धो रतिरतिः समिद्धः रौद्रो रौद्रः समिद्धः समिद्धो रौद्राः समिद्ध इति समिद्धः रौद्रो दक्षाय दक्षाय रौद्रो रौद्रो दक्षाय दक्षाय सुषमान् सुषमान् दक्षाय दक्षाय सुषमान् सुषमाङ्गदर्श्यदर्शि सुषमान् सुषमाङ्गदर्शि सुषमानिति सुषुमान् दर्शेत्तदर्शे चिकिद्विवि चिकिच्चिकिद्वि भाति भाति विभाते भाषा भाषा भाति भाति भाषा भाषा बृहता बृहता भाषा भाषा बृहता बृहता सिक्रीम सिक्रीं बृहता बृहता सिक्रीमेत्येत्यसिक्रीम सिक्रीमेते ऋषतीं ऋषतीमेत्येति ऋषति
दृशते पपादन् दृशते पपादन् अपाजन्नित्यप अजन् कृष्णान् कृष्णायत् यदेनी मेनी यद्यदेनी येने एमभ्या अभ्येने मेने एमभे वर्पसा वर्पसाभ्या वर्पसा वर्पसा भूत् जनयन् भूज्जनयन् जनयन् जोषा योषां बृहतो योषां बृहतः पितुर्बृहतो पितुः पितुर्जाञ्जां पितुर्जा ऊर्ध्वं भानमूर्ध्वमूर्ध्वं भानं सूर्यस्य भानं सूर्यस्य स्तभायन् सूर्यस्य स्तभायन् दिवस्तभायन् दिवः दिवो वसुभिर्वसुभिर्दिवो दिवो वसुभिः वसुभिरतिः वसुभिरिति वसुभिः रतिर्वे भाति भाते भद्रया भद्रो भद्रया तजमानो भद्रया तजमानः सजमान आगातगादा सजमान आगात् ससारमगातगात्ससारं जारं स्वसारञ्जारः जारो अभि अभ्येते पश्चादेत्येति पश्चात् पश्चात् सुप्रकेतैर्दिभिः सुप्रकेतैर्दिभिः सुप्रकेतैरिते सुप्रकेतैः वितिष्ठन् अग्निरग्निर्वितिष्ठन् ऋषद्भिरिति ऋषद्भिः अभिरामं राममभ्या अभिरामं यामासो बृहतो यामासो बृहतः अग्नेरग्नेरिन्धाना अग्ने शिवस्य सख्यः शिवस्य शिवस्य ईड्यस्य वृष्णो ईड्यस्य वृष्णा कृष्णो बृहतश्वासा स्वासो भामास इति सु आसा भामासो यामन् भामासो यामन्नक्तवोक्तवो यामन्नक्तवः यस्य भामासो पवन्ते भामासो पवन्ते रोतमानस्य पवन्ते रोतमानस्य बृहतो रोचमानस्य बृहतः स्तुतिवस्तु दिवो बृहतस्तु दिवाः इति सुदिवः यस्तेजिष्ठैर्यो क्रीडमद्भिरवरिशिष्ठेभिरवरिशिष्ठेभिः क्रीडमद्भिर्नक्षते सुष्मासो देहमानस्य ददृशानपवेरिति देहमानस्य स्वनयन् देहमानस्य स्वनयन् निरुद्भिरिते निरुतभेः देवतमो ऋषद्भिर्देवतमः देवतमो इति देवतमः रेवद्भिरेवद्भिः
वक्ष्यास स आवक्षि आवक्षे वक्षिमहि महि वक्षि वक्षिमहि महिनो नो महि महिनः आचच आचा आचा सत्सि सत्सि च सत्सि तस्य दिवस्पृथिव्यार्दिवः पृथिव्याः तस्य दिवस्पृथिव्याः दिवस्पृथिव्यारिते दिवः पृथिव्याः ಇಲ್ಲ ಇದಷ್ಟೇ ವಿಕಾರ ಅಷ್ಟೇ ಇಲ್ಲ ಯುವತ್ಯಾರಿತೆ ಯುವತ್ಯಾಃ ಅಗ್ನಿಸ್ತುತಕಸ್ತುತಕೋ ಗಿರಗ್ನಿಸ್ತುತಕಾಃ रभस्वान् रभस्वां इह गम्या गम्या इहे गम्या इति गम्याः दक्षे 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 प्रयक्षे यक्षि प्रप्रते यर्मि यर्मि ते तर्यर्मि मन्मे यर्मि यर्मि मन्मा भुवो भुवो मन्म मन्म भुवा यथा भुवो भुवो यथा यथा वन्द्यो वन्द्यो यथा यथा वन्द्या वन्द्यो नो वन्द्यो वन्द्यो नः हवेषु हवेषु नो हवेषु हवेष्विति हवेषु धन्वन्निव प्रभा प्रभा धन्वन्निव धन्वन्निव प्रभा धन्वन्निवेति धन्वन्न इव अस्य सि प्रभा प्रभा असि प्रपेति प्रापा असित्वन्तमस्य सित्वा त्वमग्ने त्वन्तमग्ने यक्षव यक्षवे ग्नेग्न यक्षवे यक्षवे पूरवे पूरवरि रक्षव रक्षवे पूरवे प्रत्न प्रत्न पूरवे पूरवे प्रत्न राजन् राजन् रत्न प्रत्नराजन् राजन्निधि राजन् पाजना आसो जना तस्मात् पाजना आसः आसो अभ्या अभिजना आसो जना आसो अभे सञ्चरन्ति सञ्चरन्त्यभ्या अभिसञ्चरन्ति सञ्चरन्ति गावो गावः सञ्चरन्ति सञ्चरन्ति गावाः सञ्चरन्तीति संचरन्ति उष्णमिवोष्णमिव गावो गाव उष्णमिव उष्णमिव व्रजं व्रजमुष्णमिवोष्णमिव व्रजमुष्णमिवेत्युष्णम् इव व्रजञ्यविष्टञ्यविष्टं व्रजं व्रजञ्यविष्ट देवानां देवानां दूतो दूतो देवानां देवानामस्यति देवानां देवानामसे सिमत्यानां मत्यानामस्य सिमत्यानामन्तरन्तर्मत्यानां मत्यानामन्तः अन्तर्महान् महानन्तरन्तर्महान् महांश्चरसि चरसि महान् महांश्चरसि चरसि रोचनेन रोचनेन चरसि चरसि रोचनेन रोचनेनेते रोचनेन शिशन्नन शिशं शिशन्ना पादेन्यञ्जन्यन् पादेन्यं जेन्यं वर्धयं ते जेन्यं जेन्यं वर्धयं ते वर्धयन्ति माता माता वर्धयन्ति वर्धयन्ति माता विभर्ति माता माता विभर्ति सजनस्य माना सजनस्य माना विभर्ति विभर्ति सजनस्य माना मानेते सजनस्य माना जनोरध्यति जनोर्जनोरथि अधिप्रवता प्रवताध्यधि प्रवता आयासि यासि प्रवता प्रवता आयासि प्रवतेति प्रापता यासि हरियन् हरियन् यासि यासि हरियन् हरियन् जगेशसे जगेशसे हरियन् हरियन् जगेशसे एषसे परिव पशुरिव दिगेषसे दिगेषसे पशुरिव पशुरिवावृष्टः पशुरिवावृष्टः पशुरिवेति पशुः इव अवृष्टैत्यवृष्टः अमूरा मूरा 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 अमूरा वयं वयन्न न वयं वदन्तगित्वा वयं वदन्तगित्वा चिकित्वा महित्वं महित्वं चिकित्वश्चिकित्वा महित्वं महित्वमग्ने महित्वं महित्वमग्ने महित्वमिति महित्वम् अग्ने त्वं त्वमग्ने अग्ने त्वं त्वमङ्गाङ्गत्वं त्वमङ्गाङ्गवित्से इति वित्से सदैव वृर्वृश्चरे सदैव वृश्चरति चरति वौरिर्वौरिश्चरति जिह्वजा जिह्वजा तरति तरति जिह्वजा जिह्वजा दण्डदं जिह्वजा जिह्वजा दण्ड रे
रिह्यते दण्डदण्ड्रे रिह्यते रिह्यते युवतिं युवतिं रे रिह्यते रे रिह्यते युवतिं विष्पतिर् विष्पतिर् युवतिं युवतिं विष्पतेः विष्पतिः सन् सन् विष्पतिर्विष्पतिः सन् कोचिज्जायते जायते कोचिज्जायते जायते सनयासु सनयासु जायते जायते सनयासु सनयासुनं जानं यस्तनजासु तनजासु नव्याः वने वने नव्यावने वने दस्थौ दस्थौ वने वने दस्थौ परितः परितस्तस्थो दस्थो परितः मके दुर्धोमके दुष्पलितः पलितो धूमके सोमके एतुरिति सोमके एतुः आपो स्नाता स्नातापाः वृषभो वृषभ आपो वृषभः वृषभो वृषभो न प्रवेति वेति प्रवेति एतसस्सते एतसो वेति वेति सचे एतसः एतसोऽयं यं सदे एतसत्सदे एतसोऽयं एतस इति स चेतसः प्रणयन्त प्रणयन्त जयं प्रणयन्त प्रणयन्तमर्तामर्ताः प्रणयन्त प्रणयन्तमर्ताः प्रणयन्तेति प्रणयन्त इति मर्ताः तनोत्यते एव तस्करा तस्करा तनोत्यते एव तनोत्यते एव तस्करा वेति तनोत्यजा इव तस्करावनर्गो वनर्गो तस्करा तस्करावनर्गो रशनाभिर्वनर्गो रशनाभिर्वनर्गो वनर्गो रशनाभिः वनर्गो इति वनर्गो रशनाभिर्दशभिर्दशभिरशनाभिर्दशभिः दशभिरभ्या अभिदशभिर्दशभिरभे दशभिरिति दशभिः अभ्यथेतामथेतामभ्या अभ्यथेता अधीतामित्यधीता तरिदमिदं ते अग्ने दे अग्ने व्यसे मनीषा मनीषा नव्यसे नव्यसे मनीषा मनीषा जुक्ष्व जुक्ष्व मनीषा मनीषा जुक्ष्व युक्ष्वारसं रसं युक्ष्मयुक्ष्वारसं रसन्दनरसं रसन्दान शुचयद्भिर्न शुचयद्भिः शुचयद्भिरङ्गैरङ्गैः शुचयद्भिः जातवेदो जातवेदश्च जातवेदो नमो नमो जातवेदो जातवेदो नमः जातवेद इति जातवेदः नमो नमश्चेयं चकीर्गीश्च चकीस्तदं सदङ्गेर्गेस्तदं सदमिति सदमित् वर्धने वर्धने निर्वर्धने वर्धने भूद्वर्धने वर्धने भूदिति भूत दक्षाणाग्ने तनयानि तोका तोका तनयानि तोका रक्ष रक्ष तोका तोका रक्षा रक्षोतोत रक्ष रक्षोता न उतोतनाः स्तन्वस्तन्वो नस्तन्वा अप्रजुच्छन् अप्रजुच्छन् स्तन्वस्तन्वो अप्रजुच्छन् अप्रयच्छन्नित्यप्रयुच्छन् एकः समुद्रः समुद्र एकः समुद्रः धरुणः समुद्रः धरुणाः रजेणां रजेणां धरुणो रजेणामस्मदस्मद्रजेणामस्मद अस्मद्धृतो हृदो अस्मदस्मद्धृतः हृदो भूरिजन्मा हृदो भूरिजन्मा भूरिजन्मावे भूरिजन्मेति भूरिजन्मा दष्टे विविचष्टे शक्त्यूथरूथस्य शक्तिः शक्त्यूथाः शक्ति ऊथर्निन्योरुथरूथर्निन्योः उपस्थे उपस्थस्योपस्थ उपस्थ उत्थस्य उपस्थ इत्युपस्थे मध्ये मध्ये उत्थस्य मध्ये मध्ये निहितं मध्ये निहितं पदं पदं निहितं पदं निहितमिति निहितं पदं वेरिति वे नीलं समानं नीलं वृषणो नीलं वृषणः वसानासं संवसानावसानासं जग्भिरे मनीषा पदं कवयः पदं कवयः पान्ति निपान्ति नामानि गुहा नामानि
दधिरे दधिरे नामानि नामानि दधिरे पराणि पराणि दधिरे पराणि पराणीति पराणि मायिनी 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 ऋतयिनी ऋतायिनी मायिनी मायिनी सं मायिनी मायिनी सं मायिनी इति मायिनी दधाते दधाते सं दधाते विद्वा विद्वा दधाते दधाते विद्वा दधाते इति दधाते विद्वा विद्वा शिशं जज्ञतर्जज्ञतर्शिशं शिशं जज्ञतो वर्धयन्ते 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 इति वर्धयन्ते विश्वस्य विश्वस्य नाभिं नाभिञ्चरतश्चरतो नाभिन्नाभिञ्चरतः ध्रुवस्य कवेः कवेर्ध्रुवस्य ध्रुवस्य कवेश्चित् चित्तन्तं चित्तन्तं मनसा मनसा तन्तं मनसा मनसा वियन्तो वियन्तो मनसा मनसा वियन्ताः रतस्य हि क्रियो रतस्य हि वर्तनयः सुजातं सुजातं वर्तनयो वर्तनयः सुजातमिति सुजातो वाजाय प्रतिवः प्रतिवो वाजाय वाजाय प्रतिवाः प्रतिव इति प्रतिवाः अजीवासं रोदसी रोदसी अजीवासमजीवासं रोदसी वावसाने ववसाने रोदसी रोदसी वावसाने रोदसी इति रोदसी वावसाने घृतैर्घृतैर्ववसाने वावसाने घृतैः ववसाने इति ववसाने वरुचाते वरुचाते अन्नर्गन्नैर्वावृधाते वावृधाते मथो नाम वृधाते वावृधाते मथो वरुचाते इति वरुचाते मथो ऋषीर्वावशानो वावशानो ऋषीर्वावशानः विद्वान् विद्वान् वावशानो वावशानो विद्वान् विद्वान् मध्वा मध्वा विद्वान् विद्वान् मध्वा जभार जभारो दुज्जभार दृशे दृशे जभारदृशे दृशे कङ्गं दृशे दृशे कामविद्विकाम् अन्तर्ये मेन्दरन्तर्ये मे अन्तरिक्षे मे अन्तरिक्षे अन्तरिक्षे पुराजाः पुराजा अन्तरिक्षे पुराजा इच्छन् पुराजा इच्छन् पुराजा इति पुराजा इच्छन् भूषणस्येति भूषणस्य मर्यादाः सप्त मर्यादाः कवयः कवयो मर्यादाः कवयः तदक्षस्तदक्षः कवदस्तदक्षः तदक्षस्तासां तदक्षस्तदक्षस्तासाम् कामिदिते कामे कामिद अभेदिदभे अभ्यं हुरों हुरो भ्या अभ्यं अभ्यं हुरः हुरोगाद्गादं हुरोगात् स्कम्भः उपमस्य नीले नील उपमस्य नीले नीले पथां नीले पथां विसर्गे पथां विसर्गे चरुणेषु विसर्गे चरुणेषु विसर्गे तस्थो चरुणेषु तस्थो विदितस्थौ परमे तज परमे परमे व्योमन् दक्षस्य व्योमन् दक्षस्य मन्निति व्योमन् दक्षस्य जन्मन् जन्मन्नदिते रदितेर्जन्मन्नदिते उपस्थे रदितेरुपस्थे उपस्थ इत्युपस्थे अग्निरग्निरः नो हनः प्रथमजा नो नः प्रथमजा दतस्य
ऋतस्य प्रथमजा प्रथमजा ऋतस्य ऋतस्य पूर्वे पूर्व ऋतस्य पूर्वे आयुनि वृषभो वृषभ आयुन्यायुनि वृषभः धेनुश्च पुनाति ते परिश्रुतं ते पुनाति ते परिश्रुतं पुनाति ते परिश्रुतं ಸೋಮಂ ಸೂರ್ಯಸ್ತ ಸಹಿತ ಊಟಕ್ಕೆ ನಿಲ್ಲಿಸಿ ಅಲ್ಲೇ ಒಂದರ್ಗ ಹೇಳು ते परिश्रुतं ते परिश्रुतं सोमं परिश्रुतं ते परिश्रुतं सोमं परिश्रुतं सोमं परिश्रुतं सोमं सूर्यस्य सोमं परिश्रुतं सोमं सूर्यस्य परिश्रुतं सोमं सूर्यस्य सोमं सूर्यस्य दहिता सूर्यस्य सोमं सूर्यस्य दहिता दुहिता सूर्यस्य दुहिता वारेण सत्वता वारेण सत्वता वारेण सत्वता तना
सुमदे सुमदे विश्वा वृत्राणि वृत्राणि विश्वामदे सुमदे विश्वा वृत्राणि विश्वा वृत्राणि विश्वा वृत्राणि दिघ्नते दिघ्नते वृत्राणि विश्वा वृत्राणि दिघ्नते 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 वृत्राणि वृत्राणि दिघ्नते दिघ्नत इति दिघ्नते